जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कुरु कामश्वं पुरुषानहम् अश्वपूर्वा रथमद्या हस्तिनाद प्रबोधिनीं श्रियं देवीमुपव्वये श्रीर्मा देवी जुषतां का कांसोऽस्मितां हिरण्यप्राकारम् आद्रा ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तापिहोपव्वये श्रियम् चंद्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मा देवसखं कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिं वृद्धि ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम समृद्धिं च सर्वानिर्णुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टान् करीषिणीं ईश्वरीं सर्वभूतानां तापिहोपव्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूतां मयि संभव कर्दम श्रियं वासय मे कुले मातरं तद् पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लित वसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चंद्रां हिरण्यमयी लक्ष्मीं जातवेदो महावह आर्द्रां यक्कर्णीं यष्टि सुवर्णां हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो महावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्या हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देय पुरुषा नहम्